ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीमद्भगवद्गीता पुरुषोत्तमप्राप्तियोगो नाम पञ्चदशोऽध्यायः। श्रीभगवान् उवाच ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अथश्च ऊर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः। अथश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते न अन्तो न च आदिर्न च सम्प्रतिष्ठा। अश्वत्थम् एनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव च आद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्मानमोह जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्ति अमूढाः पदम् अव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनः षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चापि उत्क्रामति ईश्वरः। गृहीत्वा एतानि संयाति वायुर्गन्धानि व अशयात्। श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणम् एव च अधिष्ठाय मनश्चायं विषयान् उपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्ति आत्मनि अवस्थितं यतन्तोऽपि अकृत आत्मानो नैनं पश्यन्ति अचेतसः। यत् आदित्यगतं तेजो जगत् भासयते अखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं। गाम् आविश्य च भूतानि धारयामि अहं वोजसा पुष्णामि च वोषधीः सर्वाः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहम् आश्रितः प्राण अपानसमायुक्तः पचामि अन्नं चतुर्विधं। सर्वस्य च अहं हृदि सन्निविष्टो मत्तो स्मृतिः ज्ञानम् अपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविद् एव च अहम्। द्वौ इमौ पुरुषौ लोके क्षरश्च अक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थो अक्षर उच्यते। उत्तमः पुरुषस्तु अन्यः परमात्मा इति उदाहृतः। यो लोकत्रयम् आविश्य बिभर्ति अव्ययम् ईश्वरः। यस्मात् क्षरम् अतीतोऽहम् अक्षराद् अपि च उत्तमः। अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यो मामेवम् असम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रम् इदम् उक्तं मया अनघ। एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अहं वैश्वानरो भूत्वा प्राणिनां देहम् आश्रितः प्राण अपानसमायुक्तः पचामि अन्नं चतुर्विधम्। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमप्राप्तियोगो नाम पञ्चदशोऽध्यायः।